अनादित्वान् निर्गुणत्वात् परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते अनादित्वा अनादित्वादिमिदाघत अनादित्वा तर्वत द्वित्वक्षं नाकिनावत् अनादित्वान् अनि मुपलि तर्वत निर्गुणत्वात् मामेदाघात निर्गुणत्वात् अनादित्वान् निर्गुणत्वात् परमात्मायमव्ययः परमात्माय तर्वत मव्ययः मामेद आघातः परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय शरीरस्थो रामेदाघात शरीरस्थोऽपि कौन्तेय का औत्त्वमुतो दानिमीद आघात चिविरिलो य ह्रस्वमु शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते హ్రస్వము వెంటనే కరోతి పలుకుతూ నకరో తినరో నకరోతి లిప్యతే మూల శ్లోకానుసారము ఒకటవ చరణంలోని చివరి అక్షము పొల్లుతా రెండవ చరణంలోని మొదటి అక్షము ప కలిపి సంయుక్త అక్షము ప అని పలుకుతూ రెండు చరణములు కలిసి పాడాలి इप् अनादित्वान् निर्गुणत्वात् परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते